नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। विष्णोत्मुकम् वीर्याणि प्रवाचय्य पार्थिवानि विममे रजागुंसि योऽस्कभायदुत्तरगुं सधस्थम् विचक्रमाणस्त्रेधारुगाय विष्णोरराटमसि विष्णो पृष्ठमसि विष्णोऽस्य प्रेष्ठो विष्णोऽस्योरसि विष्णो ध्रुवमसि वै विष्णवमसि विष्णवे त्वा तदस्य प्रियमभिवासो अस्याम् नरो यत्र देवय भो मदन्ति गुरुक्रमस्य सखि बन्धुरिच्छा विष्णोः पदे परमे मद्भवुत्सह प्रदद्विष्णस्तव ते वीर्याय मृगान भीमः कुचरा गिरिष्टाः यस्योरिषत्रिषु विक्रमणेषु अधिक्षिजन्ति भुवनानि विश्वा परामात्रया तनुवावृधाना न ते महित्वमन्वश्नुवन्ति।